भारतीयैकता साधकं संस्कृतम्। भारतीयत्व सम्पादकं संस्कृतम्। ज्ञानपुञ्ज प्रभादर्शकं संस्कृतम्। सर्वदानन्द सन्दोहदं संस्कृतम्। सर्वमस्तिष्क संस्कारकं संस्कृतम्। सर्ववाणी परिष्कारकं संस्कृतम्। सत्पथ प्रेरणादायकं संस्कृतम्। सद्गुणग्राम सन्धायकं संस्कृतम्। विश्वबन्धुत्व विस्तारकं संस्कृतम्। सर्वभूतैकताकारकं संस्कृतम्। सर्वतः शान्ति संस्थापकं संस्कृतम्। पञ्चशील प्रतिष्ठापकं संस्कृतम्। त्याग सन्तोष सेवाव्रतं संस्कृतम्। विश्वकल्याण निष्ठायुतं संस्कृतम्। ज्ञान विज्ञान सम्मेलनं संस्कृतम्। भुक्ति मुक्ति द्वयोद्वेलनम्।